श्री गणेशाय नमः। अंगलद्रक्तमुंडावली कंठमाला महोघोररा वासुदंशाकराला विवस्त्रास्मशानालया मुक्तकेशी महाकाल कामाकुला कालिकेयं भुजे वामयुग्मे शिरोसिं दधाना वरं दक्षयुग्मे भयं वै तथैव सुमध्यापि तुंगस्तना भारनम्रा लसद्रक्तसृक्वद्वया सुस्मितास्य शवद्वन्द्वकर्णावतंसां सुकेशी लसत्प्रेतपाणिं प्रयुक्तैककाञ्चे शवाकारमञ्चाधिरूढा शिवाभीश् चतुर्दिक्षु शब्दायमानाभिरेजे ॐ विरञ्चादिदेवाश्रयस्ते गुणाश्रीन् समाराध्यकालीन् प्रधाना बभूभुः अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयन्न विन्दन्ति देवः जगन्मोहनीयं तु वाग्वादिनीयं सुहृत्पोषणी शत्रुसंहारणीयम् वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयन्न विन्दन्ति देवः यं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थं प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयन्न विन्दन्ति देवः सुरापानमत्तासु भक्तानुरक्ता लसत्पूतचित्ते सदाविर्भवत्ते जपध्यानपूजा सुधाधोतपङ्का स्वरूपं त्वदीयन्न विन्दन्ति देवः चिदानन्दकन्दं हसन्मन्दमन्दौ शरच्चन्द्रकोटिप्रभापुञ्जबिम्बं मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयन्न विन्दन्ति देवः महामेघकाली सुरक्तापि शुभ्रा कदाचिद् विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयन्न विन्दन्ति देवः क्षमा स्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयन्न विन्दन्ति देवः यदि ध्यानयुक्तं पठेद्यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्तिः स्वरूपं त्वदीयन्न विन्दन्ति देवः। श्री गणेशाय नमः। ॐ रक्ष रक्ष जगन्माते देवि मङ्गलचण्डिके हारिके विपदारार्षे हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलदायिके शुभे मङ्गलदक्षे च शुभे मङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सता मङ्गलदे देवे सर्वेषां मङ्गलालये पूज्ये मङ्गलवारे च मङ्गलाभीष्टदेवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठा देवे मङ्गलांश मङ्गले संसार मङ्गलाधारे पारे च सर्वकर्मणा देव्यच्छ मङ्गलं स्तोत्रं यः शृणोति समाहितः प्रतिमङ्गलवारे च पूज्ये मङ्गलसुखप्रदे तन्मङ्गलं भवेत् तस्य न भवेत् तन्मङ्गलं वर्धते पुत्रपौत्रश्च मङ्गलञ्च दिने दिने माम रक्ष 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 ॐ मंगल मंगले। श्री गणेशाय नमः। ॐ शृणु देवि प्रवक्ष्यामि अप्रकाश्यं महीतले श्रुत्वा पठित्वा कवचं सर्वसिद्धिमवाप्नुया ॐ पार्वती मस्तकं पातु कपालं जगदम्बिका कपालं चापि गडं च दुर्गा पातु महेश्वरी विश्वेश्वरी सदा पातु नेत्रञ्च शिवसुन्दरी करुणो नारायणी पातु मुखं नीलः सरस्वती कण्ठं मे विजया पातु वक्षो मूलं शिवप्रिया नाभिदेशं जगद्धात्री जगदानन्दवल्लभा हृदयं चण्डिका पातु बाहु परमदेवता केषाञ्च पञ्चमी विद्या सभायां पातु भैरवी नित्यानन्दायश पातु लिङ्गं लिङ्गेश्वरी सदा भवानी पातु मे पुत्रं पतिं मे पातु दक्षजा कामाख्या देहकमलं पातु नित्यं न भोगतं महाकुण्डलिनी नित्यं पातु मे जठरं शिवा वह्निजाया सदा यज्ञं पातु कर्म स्वधा पुनः अरण्ये विजने पातु दुर्गा देवी रणे वने
जले पातो जगन्माता देवी त्रिभुवनेश्वरी इत्येवं कवचं देवी दुर्ण्ययं राजमोहनं जपेन् मन्त्रं क्षितितले वशं याति महीपतिः पूजया वर्या भक्त्या प्रियया च विनाशिवे केवलं जपमात्रेण सिद्ध्यते वन संशयः यः पृच्छाते निगदिता कथिता वरवर्णिनी इदानीं देवदेवेशे किं भूयः श्रेतुमिच्छसि श्री गणेशाय नमः ॐ ह्रीं श्रीं क्लीं सर्वपूज्ये देवी मङ्गलचण्डिके ऐं क्रूं फट् स्वाहितेवं चापेक्विंशाक्षरो मनुः पूज्य कल्पतरुचैव भक्तानां सर्वकामदः दशलक्ष जपेनैव मन्त्रसिद्धिर्भवे नृणां मन्त्रसिद्धिर्भवेद्यस्य स विष्णुः सर्वकामदः ध्यानञ्च श्रूयतां ब्रह्मन् वेदोक्तं सर्वसम्मतं देवीं षोडशवर्षीयां शश्वत् सुस्थिर यौवनां सर्वरूप गुणाढ्यं च कोमलाङ्गी मनोहरां श्वेतचम्पकवर्णाभां चन्द्रकोटिसमप्रभां वह्निशुद्धांशुकाधानां रत्नभूषणभूषितां बिभ्रतिं कबरीभारं मल्लिकामाल्यभूषितं बिम्बोष्टिं सुदतिं शुद्धां शरत्पद्मनिभाननां ईषद्भास्य प्रसन्नास्यां सुनीलोलल्पलोचनां जगद्धात्रीं च दात्रीं च सर्वेभ्यः सर्वसम्पदां संसारसागरे घोरे कोतरूपां वरां भजे देव्यांश ध्यानमि एवं स्तवनं श्रूयता मुने प्रयतः सङ्कटग्रस्तो येन तुष्टाव शङ्करः रक्ष रक्ष जगन्मातर्देवि मङ्गलचण्डिके हारिके विपदां राशेर्हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलचण्डिके शुभे मङ्गलदक्षे च शुभमङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सतां मङ्गलदे देवि सर्वेषां मङ्गलालये पूज्या मङ्गलवारे च मङ्गल लाभेष्ट दैवते पूज्य मंगल भूपस्य मनुवंशस्य संततम् श्री गणेशाय नमः ॐ मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मज कुजौ भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः रोष्ठेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठे ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तञ्च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्य तत्पठनीयं सदा नुर्विहे न तेषां भौमजा पीडा स्वल्पापि भवति क्वचे अङ्गारक महाभाग भगवन् भक्तवत्सल त्वं नमामि ममाशेष ऋणमाशु विनाशय ऋणरोगादिदारिद्र्यं केचान ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्र दुरारार्ध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हर्षितः क्षणा विरिञ्चि शक्रविष्णूणां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणं दारिद्र्यदुःखेन शत्रूणाञ्च भयात्ततः एभिर्द्वादशभिः श्लोकैः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा श्री गणेशाय नमः ॐ श्री सीतारामचन्द्राभ्यां नमः ॐ ततः सः तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्ता तोष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीतालक्ष्मणसयुतः रामचन्द्र सहायो मां किं करिष्यतुं यं मम ॐ हनुमाञ्जनी सुनो वायुपुत्रो महाबलः महालाङ्गुलनिक्षेपैर्निहिताखिल राक्षसः श्रीराम हृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहिते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य तां शक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निःशङ्कः विजितस्त्वया दुर्नि
निरीक्षोऽपि देवानि तद्बलं दर्शयाधुना यया लङ्का प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्पुरेत्युग्रतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ते विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्ट विनिर्मुक्तो लभते वाञ्छित फलम् ग्रह भूतार्दिते घोरे रणे राजभये थवा त्रिवारं पठेनात् शीघ्रं नरो मुच्येत् संकटा।